श्रीमद्रामायणे सुन्दरकाण्डे 38 सर्गः। ततः स कपिशार्दूलः तेन वाक्येन हर्षितः सीताम् उवाच। तच्छ्रुत्वा वाक्यं वाक्यविशारदः युक्तरूपं त्वया देवी भाषितं शुभदर्शने सदृशं स्त्रीस्वभावस्य साध्वीनां विनयस्य च स्त्रीद्वान्नत्वं समर्थासि सागरं व्यतिवर्तितुं मामधिष्ठाय विस्तीर्णं शतयोजनमायतं द्वितीयं कारणं यच्च ब्रवीषि विनयान्विते रामात् अन्यस्य नार्हामि संस्पर्शमिति जानकी एतत्ते देवि सदृशं पत्न्यास्तस्य महात्मनः काह्यन्या त्वामृते देवी ब्रूयात् वचनमीदृशं श्रोष्यते चैव काकुत्स्थः सर्वं निरवशेषतः चेष्टितं यत्त्वया देवी भाषितं च ममाग्रतः कारणैर्बहुभिर्देवी रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत्समुदीरितं लङ्काया दुष्प्रवेशद्वात् दुस्तरत्वान्महोदधेः सामर्थ्यात्मनश्चैव मयैतत्समुदीरितम् इच्छामि त्वां समानेतुम् अद्यैव रघुबन्धुना गुरुस्नेहेन भक्त्या च ज्ञानदैतदुदाहृतं यदि नोत्सहसे यातुं मया सार्धमनिन्दिते अभिज्ञानं प्रयच्छ त्वं जानीयात् राघवो हि यत् एवमुक्ता हनुमता सीता सुरसुतोपमा उवाच वचनं मन्दं बाष्पप्रकृतिदक्षरम् इतं श्रेष्ठमभिज्ञानं ब्रूयास्त्वं तु मम प्रियं शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा तापसाश्रमवासिन्याः प्राजमूलफलोदके तस्मिन् सिद्धाश्रिते देशे मन्दाकिन्याः दूरतः तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिलक्लिन्ना तवाङ्के समुपाविशम् ततो मांससमायुक्तो वायसः पर्यतुण्डयत् तमहं लोष्टमुद्यम्य वारयामि स्म वायसं धारयन् स च मां काकः तत्रैव परिलीयते न चाप्युपारमन्मांसात् भक्षाति बलिभोजनः उत्कर्षन्त्यां च रशनां क्रुद्धाया मयि पक्षिणे सस्यमाने च वसने ततो दृष्टा त्वया ह्यहं त्वयापहसिता चाहं क्रुद्धा संलज्जिता तथा भक्षगर्देन काकेन दारिता त्वामुपागता आसीनस्य च ते श्रान्ता पुनरुत्सङ्गमाविशं कृत्यन्ती च प्रहृष्टेन त्वयाहं परिसान्विता बाष्पपूर्णमुखी मन्दं चक्षुषी परिमार्जति लक्षिताहं त्वया नाथ वायसेन प्रकोपिता परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहं चिरं पर्यायेन प्रसुप्तश्च ममाङ्के भरदाग्रजः स तत्र पुनरेवात वायसः समुपागमत् ततः सुप्तप्रबुद्धां मां राघवाङ्गासमुद्दितां वायसः सहसागम्य विररादस्तनान्तरे पुनः पुनरदोत्पत्य विददार समामृशम् ततः समुक्षितो रामो मुक्तैषोणितबिन्दुभिः वायसेन ततस्तेन बलवत्क्लिश्यमानया समया बोधितः श्रीमान् सुखसुप्तः परन्तपः समां दृष्ट्वा महाबाहुः विदुन्नां स्तनयोस्तदा
आशीविषैव क्रुद्धः श्वसन् वाक्यमभाषत केन तेनागनासोरु विक्षतं वैस्तनान्तरं तक्रीडति सरोषेण पञ्चवक्त्रेण भोगिना वीक्षमाणस्ततस्तं वै वायसं समुदैक्षत नखैः मामेवाभिमुखं स्थितं पुत्रः किल स शक्रस्य वायसः पततां वरः धरान्तरगतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहुः कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूरां मतिमतां वरः सदर्भं संस्तराद्गृह्य ब्राह्मेणास्त्रेण योजयत् सदीप्तैव कालाग्निः जज्ज्वालाभिमुखो द्विजं सतं प्रदीप्तं चिक्षेप दर्भं तं वायसं प्रति ततस्तं वायसं दर्भः सोम्बरेणुजगामतम् अनुस्मृतस्तदा काको जगाम विविधां गतिं त्राणकामयिमं लोकं सर्वं वै विचचारः स पित्रा च परित्यक्तः सूरैः सर्वैर्महर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः सतं निपतितं भूमौ शरण्यः शरणागतं वधार्हमपि काकुत्स्थः कृपया पर्यपालयत् परिद्यूनं विषण्णं च सतमायान्तमब्रवीत् मोघं कर्तुं न शक्यं तु ब्राह्ममस्त्रं तदुच्यतां हिनस्तु दक्षिणाक्षित्वच्चरयित्यतसोऽब्रवीत् ततस्तक्षासि काकस्य हिनस्ति स्म स दक्षिणं दत्त्वा स दक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयं मत्कृते काकमात्रे तु ब्रह्मास्त्रं समुदीरितं कस्माद्यो मां हरे त्वत्तः क्षमसे तं महीपते कुरुष्व महोत्साहः कृपामयि नरर्षभः त्वया नाथवती नाथ ह्यनाथा इव दृश्यते आनृशंस्यं परो धर्मः त्वत्त एव मया श्रुतः जानामि त्वां महावीर्यं महोत्साहं महाबलम् अपारपारमक्षोभ्यं गाम्भीर्यात् सागरोपमं भर्तारं ससमुद्राय धरण्या वासवोपमम् एवमत्र विदां श्रेष्ठः सत्यवान् बलवानपि किमर्थमस्त्रं रक्षस्सु न योजयसि राघव न नागा नाभिगन्धर्वा नासुरा न मरुद्गणा रामस्य समरे वेगं शक्ता प्रतिसमीहितुं तस्य वीर्यवदः कश्चित् यत्यस्ति मयि सम्भ्रमः किमर्थं न शरैस्तीक्ष्णैः क्षयं नयति राक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः कस्य हेतोर्न मां वीरः परित्राति महाबलः यदि तौ पुरुषव्याघ्रौ वायुवग्निसमतेजसौ सुराणामपि दुर्दर्शौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चित् महदस्ति न संशयः समर्धावपि तौ यन्मां नावेक्षेते परन्तपौ वैदेह्या वचनं श्रुत्वा करुणं शाश्रुभाषितम् अदाब्रवीन् महातेजा हनुमान् मारुतात्मजः त्वच्छोकविमुखो रामो देवि सत्येन मे शपे रामे दुःखाभिपन्ने च लक्ष्मणः परितप्यते
कदञ्चित् भवति दृष्टा न काल परिशोचितुम् इमं मुहूर्तं दुःखानां रक्षस्यन्तम् अनिन्दिते तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे क्रूरं रावणं सह बान्धवं राघवस्त्वां विशालाक्षी नेष्यति स्वां पुरीं प्रति ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हरयोऽपि समागताः इत्युक्तवती तस्मिन् च सीता सुरसुतोपमा उवाच शोकसन्तप्ता हनुमन्तं प्लवङ्गमं कौसल्यालोकभर्तारं शुशुवेयं मनस्विनी तं ममाते सुखं पृच्छ शिरसा चाभिवादय सजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यं च विशालायां पृथिव्यामपि दुर्लभं पितरं मातरं चैव सम्मान्याभिप्रसाद्य च अनुप्रव्रजितो रामं सुमित्रायेण सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थं भ्रातरं पालयन् वने सिंहस्कन्धो महाबाहुः मनस्वी प्रियदर्शनः पितृवत् वर्तते रामे मातृवन्मां समाचरन् ह्रियमाणां तदो वीरो न तु मां वेद लक्ष्मणः वृद्धोपसेवी लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रप्रियश्रेष्ठः सदृशस्वशुरस्य मे मत्तप्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तो धुर्यस्यान्तु तामुद्वहति वीर्यवान् यं दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेत् सममार्ताय कुशलं वक्तव्यो वचनान् मम मृदुर्नित्यं शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठ दुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम राघवस्तत्समारम्भात् मयि यत्नपरो भवेत् इदं ब्रूयाच्च मे नातं शूरं रामं पुनः पुनः जीवितं धारयिष्यामि मासं दशरथात्मज ऊर्ध्वं मासान्न जीवेयं सत्येनाहं ब्रवीमि ते रावणेनोपरुद्धां मां निकृत्य पापकर्मणा त्रातुमर्हसि वीरत्वं पातालादिव कौशिकीं ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरो मणिरत्नम् अनुत्तमम् अङ्गुल्या योजयामास न ह्यस्य प्राभवद्भुजः मणिरत्नं कपिवरः प्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा प्रणदपार्श्वदस्थितः हर्षेण महता युक्तः सीता दर्शनजेन सह हृदयेन गतो रामं शरीरेण तु निष्ठितः मणिवरमुपगृह्य तं महार्हं जनकनृपात्मजया धृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखितमना प्रतिसङ्ग्रमं प्रपेदे मणिवरमुपगृह्य तं महार्हं जनकनृपात्मजया धृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः
सुखितमना प्रतिसङ्ग्रमं प्रभेदे इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 38 सर्गः। श्रीहरे नमः। श्रीहरे नमः। श्रीहरे नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।